Namaste devotees. Today it is Chauthi of Budhavar and this Chauthi has come in Adhika Masa. So I am chanting a very powerful Sri Ganesha Kilaka mantra. This mantra is taken from Mudgala Purana. By chanting this mantra today with devotion for complete 108 times each in the morning and evening, 1000 times more Punya Phala will be obtained. Sankashta, that is, difficulties will be destroyed and prosperity will be obtained. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Also comment as Om Shri Ganeshaya Namaha. Samadhishtam Changirasa Mahyam Guhyatamam Param सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा
मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य
कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा
मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य
कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानदा समादिष्टं चाङ्गिरसा
मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परम् सिद्धिदं वै गणेशस्य कीलकं शृणु मानद।